ॐ ऋषिरुवाच इत्याकर्णवचो देव्या सदूतोमर्षपूरितः समाचष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमार्कर्यात् सुरात्ततः सक्रोह प्रागदैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशुत्वं सुसैन्यपरिवारितः तामानयबलादुष्टां केशाकर्षणविह्वलां तत्परित्राणदः कश्चित् यदि वो तिष्ठते परः स हन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः मृजः सहस्राणामसुराणां धृतं ययौ स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चैप्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत्पीत्याद्य मद्भत्तारमुपैष्यति ततो बलान्यां येन केशाकर्षणविह्वलां देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं ततः किं ते करोम्यहम्। ऋषिरुवाच इत्युक्तस्सोऽभ्यधावत्तावसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका तदा अथ क्रुद्धं महासैन्यम् असुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वगैः ततो दुरसुरः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्प्रकरप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चागरेणान्यान् जगानसमहासुरान् केषांश्चित्पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण चिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौच रुधिरं कोष्ठादन्येषां दुतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिना देव्या वाहनेनातिकोऽपि न श्रुत्वा तमसुरं देव्या निगतं धूम्रलोचनं बलं चक्षैदं कृष्णं देवी केसरिना ततः चुकोपदैत्याधिपतिः शुम्भप्रस्फरितागरः आज्ञापयामास चतो चण्डमुण्डो महासुरो हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितो तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्वबद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दृष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकां महादेव्यै नमः।